जय गणेश, जय गणपति। आइए दिव्य संकट हरण अष्टकम गणेश स्तोत्र का श्रवण करें। यह पवित्र स्तोत्र आपके जीवन से सभी संकटों, विघ्नों और विपत्तियों को दूर करता है। इसके नियमित श्रवण से भगवान गणेश की अपार कृपा प्राप्त होती है। हमने इस स्तोत्र को 5 बार श्रवण के लिए उपलब्ध कराया है। भक्ति भाव से सुने और भगवान गणेश का आशीर्वाद प्राप्त करें। ओम ओंकार रूपम त्रयमिति च परम यत्स्वरूपम तुरीयम श्रीगुण्यातीत नीलम कलयति मनसा तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति बम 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल्लोलमतालिमालां ह्रीं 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 कारपिङ्गं सकलमुनिवर धेयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 रामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्प्ययज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठ ठठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये पूर्वपीठं त्रिकोण तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्व शुद्धरेखा वसुदलकमलम्बो स्वतेजश्चतुस्रं मध्ये ओङ्कारबीजं तदनु भगवतः स्वङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा सदिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यं मोदकारां स्तुतियुतविलसगीतवादिरनादै राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी दूतवादेऽपि वीरो यशेषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकं सम्पूर्णम्। ॐ
ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयं श्रीगुण्यातीतनीलं कलयति मनसा तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति बं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल् लोलमतालिमालां ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 रामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्प्ययज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठ ठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये पूर्वपीठं त्रिकोण तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्वा शुद्धरेखा वसुदलकमलम्बो स्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दशदिशि विदिता वा ध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यं मोदकानां स्तुतियुतविलसगीतवादिरनादै राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी दूतवादेऽपि वीरो यशेषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकं सम्पूर्णम्। ॐ
ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयं श्रीगुण्यातीतनीलं कलयति मनसा तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति बं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल्लोलमतालिमालां ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 रामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्प्ययज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठ ठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये पूर्वपीठं त्रिकोण तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्व शुद्धरेखा वसुदलकमलम्बो स्वतेजश्चतुस्रं मध्ये ओङ्कारबीजं तदनु भगवतः स्वङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धि बहुल गणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा सदिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यं मोदकानां स्तुतियुतविलसगीतवादिरनादै राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी दूतवादेऽपि वीरो यशेषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकं सम्पूर्णम् ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयं श्रीगुण्यातीतनीलं कलयति मनसा तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो
व्यापकं चिन्तयन्ति बं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं दधति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल्लोलमतालिमालां ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 रामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्प्ययज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठ ठ ठ सहितै पल्लवै सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये पूर्वपीठं त्रिकोण तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्व शुद्धरेखा वसुदलकमलम्बो स्वतेजश्चतुस्रं मध्ये हुङ्कारबीजं तदनु भगवतः स्वङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दशदिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यं मोदकानां स्तुतियुतविलसगीतवादित्रनादै राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मीः सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोकाः पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी दूतवादेऽपि वीरो यशेषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकं सम्पूर्णम् ॐ ओंकार
पररूपं त्रयमिति च परं यत्स्वरूपं तुरीयं श्रीगुण्यातीतनीलं कलयति मनसा तेजसिन्दूरमूर्तिं योगीन्द्रैर्ब्रह्मरन्ध्रैः सकलगुणमयं श्रीहरीन्द्रेण सङ्गं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति बं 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 विघ्नराजं भजति निजभुजे दक्षिणे न्यस्तशुण्डं क्रं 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 क्रोधमुद्रा दलितरिपुबलं कल्पवृक्षस्य मूले दं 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 दन्तमेकं ददति मुनिमुखं कामधेन्वानिषेव्यं धं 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 धारयन्तं धनदमतिधियं सिद्धिबुद्धिद्वितीयं तुं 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 तुङ्गरूपं गगनपथिगतं व्याप्नुवन्तं दिगन्तान् क्लीं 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 कारनाथं गलितमदमिलल्लोलमतालिमालां ह्रीं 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 कारपिङ्गं सकलमुनिवर ध्येयमुण्डं च शुण्डं श्रीं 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 श्रयन्तं निखिलनिधिकुलं नौमि हेरम्बबिम्बं लौं लौं लौङ्कारमाद्यं प्रणवमिव पदं मन्त्रमुक्तावलीनां शुद्धं विघ्नेशबीजं शशिकरसदृशं योगिनां ध्यानगम्यं डं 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 रामरूपं दलितभवभयं सूर्यकोटिप्रकाशं यं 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 यज्ञनाथं जपति मुनिवरो बाह्यमभ्यन्तरं च हुं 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 हेमवर्णं श्रुतिगणितगुणं शूर्पकर्णं कृपालुं ध्येयं सूर्यस्य बिम्बं युरसि च विलसत् सर्प्ययज्ञोपवीतं स्वाहा हुं फट् नमोऽन्तेष्ठ ठठ ठ सहितैः पल्लवैः सेव्यमानं मन्त्राणां सप्तकोटिप्रगुणित महिमाधारमीशं प्रपद्ये पूर्वपीठं त्रिकोण तदुपरि रुचिरं षट्कपत्रं पवित्रं यस्योर्ध्व शुद्धरेखा वसुदलकमलम्बो स्वतेजश्चतुस्रं मध्ये ओङ्कारबीजम् अदनु भगवतः स्वाङ्गषट्कं षडस्त्रे अष्टौ शक्तिश्च सिद्धि बहुलगणपतिर्विष्टरश्चाष्टकं च धर्माद्यष्टौ प्रसिद्धा दशदिशि विदिता वाध्वजाल्यः कपालं तस्य क्षेत्रादिनाथं मुनिकुलमखिलं मन्त्रमुद्रामहेशम् एवं यो भक्तियुक्तो जपति गणपतिं पुष्पधूपाक्षताद्यै नैवेद्यं मोदकारां स्तुतियुतविलसगीतवादिरनादै राजानस्तस्य भृत्या इव युवतिकुलं दासवत्सर्वदास्ते लक्ष्मी सर्वाङ्गयुक्ता श्रयति च सदनं किङ्कराः सर्वलोका पुत्राः पुत्र्यः पवित्रा रणभुवि विजयी दूतवादेऽपि वीरो यशेषो विघ्नराजो निवसति हृदये भक्तिभाग्यस्य रुद्रः इति संकष्टहरणं गणेशाष्टकं सम्पूर्णम्।